ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यं ग्रन्थं वयं पठन्तः स्मः। गतपाठे अस्माकं तत्र समासाश्रयविधिप्रकरणस्य तत्र उपसंहारः जातः। तत्प्रकरणं समाप्तिं गतं। तद्गता व्याख्या च समाप्तिं गता बालमनोरमा सम्पन्नतां गता। तत्र अस्माभिः कारस्करो वृक्षः इति सूत्रं पठितं। तत्र कारस्कर इति शब्दे सुटः निपातनविधानं ज्ञातं। कारस्करः इति उदाहरणं साधितं। ततः परम् अन्तिमं सूत्रं तस्य प्रकरणस्य पठितं। पारस्करप्रभृतीनि च संज्ञायाम् इति। तत्रोक्तं यत् एतानि ससुट्कानि निपात्यन्ते इति। नाम पारस्करप्रभृतीनि गणे ये पठिताः सन्ति शब्दाः तेषु सुडागमः निपात्यते इति। तत्र पारस्करः किष्किन्धा इत्यादीनां रूपाणाम् अस्माभिः सिद्धिः कृता। तदनन्तरं वार्तिकं पठितं। तद्बृहतोः करपत्योश्चोरदेवतयोः सुट्तलोपश्च इति। तस्य च उदाहरणद्वयं साधितं। तस्करः बृहस्पतिः इति। ततः परं पुनः वार्तिकान्तरं पठितं। प्रायस्य चित्तिचित्तयोः इति। तत्रापि सुटः आगमस्य एव व्यवस्था दृष्टा। उदाहरणद्वयं साधितं। प्रायश्चित्तिः प्रायश्चित्तम् इति। पुनः पारस्करादिगणः आकृतिगणः इति कृत्वा वनस्पतिः परश्शतम् इत्यादयः प्रयोगाः अपि ससुट्काः सिद्ध्यन्ति इति तत्र विशिष्टा व्यवस्था अस्माभिः विशिष्टेषु एषु प्रयोगेषु सुटः विषये दृष्टा। एवञ्च पञ्चत्रिंशः पाठः अन्तिमः पाठः समासाश्रयविधिप्रकरणस्य समाप्तिं गतः। ततः अग्रे इदानीम् अस्माभिः अग्रिमं प्रकरणं ग्रन्थस्यास्य आरभ्यते। तच्च प्रकरणं भवति तत्र तद्धितप्रकरणं। तत्र तद्धितप्रकरणे अस्मिन् प्रत्ययाः भवन्ति इति वयं जानीमः। किञ्च तद्धितस्य अधिकारः अथवा तद्धितक्षेत्रम् अष्टाध्याय्यां कुतः आरभ्य क्व यावत् वर्तते इति अयं विषयः अस्माभिः स्त्रीप्रत्ययप्रकरणे पठितः आसीत्। भवन्तः स्मरेयुः। तद्धिताः चतुर्थाध्यायस्य प्रथमपादस्य षट्सप्ततितमात् सूत्रादारभ्य समग्रः चतुर्थः अध्यायः ततः समग्रः पञ्चमश्च अध्यायः तत्र अन्तर्भवति। पञ्चमाध्यायस्य समाप्तिं यावत् एवं किल। तद्धिताः इति चतुर्थाध्यायस्य प्रथमसूत्रादारभ्य पञ्चमाध्यायस्य समाप्तिं यावत् तद्धिताधिकारः वर्तते। नाम तत्र तद्धितसम्बद्धाः अथवा तद्धितप्रत्ययविधायकाः प्रत्ययाः अथवा तद्धितसम्बद्धव्यवस्थापकाः प्रत्ययाः अथवा तद्धितसम्बद्धव्यवस्थापराणि सूत्राणि अस्माभिः अस्मिन् प्रकरणे पठिष्यन्ते। एवं किल। एते प्रत्ययाः तद्धितप्रत्ययाः प्रातिपदिकात् भवन्ति इत्यपि वयं जानीमः।
तद्धिताः इत्यस्य तत्र विग्रहः अपि अस्माभिः तद्धिताः इति सूत्रपठनवेलायाम् इति अधिकारसूत्रपठनवेलायां कृतः आसीत्। तत्र तेभ्यः हिताः तद्धिताः एवं तत्र चतुर्थी समासः उच्यते। हितयोगे चतुर्थी भवति इत्यपि अस्माभिः पठिता वर्तते व्यवस्था तत्र विभक्त्यर्थप्रकरणे। एवञ्च तेभ्यः प्रयोगेभ्यः हिताः नाम तेभ्यः हिताः नाम तेभ्यः प्रयोगेभ्यः हिताः। ते के नाम तेभ्यः केभ्यः नाम तेभ्यः प्रयोगेभ्यः हिताः। प्रयोगाः के शब्दाः एव वैदिके वाङ्मये अथवा लौकिके वाङ्मये सन्ति तावत् ये शब्दाः तेषां शब्दानां निर्माणाय अथवा निर्माणाय इति तु न वक्तव्यं परन्तु तदेव अन्वाख्यानपरकनिर्माणाय इति वा नाम अन्वाख्यानाय अथवा व्युत्पादनाय हितकराः भवन्ति ये प्रत्ययाः ते प्रत्ययाः तद्धितप्रत्ययाः भवन्ति ये च अस्माभिः इतः अग्रे पठिष्यन्ते। यथा अण् अच् अक् ठक् ठञ् कैं मतुप् घञ् मयट् एतादृशाः प्रत्ययाः तमप् तरप् एतादृशाः प्रत्ययाः अत्र अस्माभिः पठिष्यन्ते। किञ्च ग्रन्थकारः प्रायशः अग्रे तत्र अष्टाध्यायीसूत्रक्रमेण एव एतान् तद्धितप्रत्ययान् वक्ष्यति। अत्र अष्टाध्यायीक्रमभङ्गता नास्ति। कुतः? यतः अष्टाध्यायीक्रमम् एव तत्र प्रक्रियादृष्ट्या अपि युज्यते, सिद्धान्तदृष्ट्या तु अस्ति एव। अतः तत्क्रमम् आदाय एव प्रायशः अत्र ग्रन्थकारः सूत्राणि व्याख्यास्यति। क्वचित् तत्तत् तद्धितप्रयोगसम्बद्धा अन्यत्र विद्यमाना व्यवस्था अष्टाध्याय्यां या वर्तते, यथा आदिवृद्धिः वर्तते, गुणः वर्तते अथवा अन्या काचित् व्यवस्था वर्तते, तद्धितसम्बद्धः लुक् यदि वर्तते कश्चन, तर्हि अध्यायान्तरात् तत्र तत्र तानि सूत्राणि स्वीकरिष्यति। परन्तु तद्धितविषयकः यः अत्र चतुर्थाध्यायस्य पञ्चमाध्यायस्य च तद्धितविषयकं यत् सूत्रं वर्तते तत् प्रायशः अष्टाध्यायीक्रमानुसारमेव अग्रे वदिष्यति। अतः यदि वयं तद्धितप्रकरणे इतोपि तत्र गतिं कर्तुम् इच्छामः तर्हि अवश्यमेव तत्र अस्माभिः अष्टाध्याय्याः पारायणम् आरब्धव्यं। तत्र एकैकस्य पादस्य पारायणं वयं प्रतिदिनं कर्तुं शक्नुमः, अथवा एकैकस्य अध्यायस्यापि पारायणम्, अद्य चतुर्थाध्यायस्य श्वः पञ्चमाध्यायस्य, एवं रीत्या पारायणं तत्र वयं कर्तुं शक्नुमः। एवं किल? तत्र किं कथयति इति पश्यन्तु। आरम्भे नाम प्रकरणस्य आरम्भे कथयति अथ तद्धिताधिकारप्रकरणं, नाम तद्धिताधिकारः इदानीम् आरभ्यते। तद्धितस्य च अधिकारः कुतः यावत् क्व यावत् भवति इति अस्माभिः ज्ञातमेव। अत्रापि अवान्तराधिकाराः बहवः, अवान्तरप्रकरणानि बहूनि कृतानि वर्तन्ते। यथा अस्माभिः तत्र अपत्याधिकारप्रकरणं वर्तते, एवं किल? ततः तत्र तदेव चातुरार्थिकप्रकरणं वर्तते, प्राग्दिव्यतीयप्रकरणं वर्तते। एवं रीत्या प्रकरणशः तत्र सर्वेपि तद्धिताः, अवान्तरप्रकरणशः सर्वेपि तद्धिताः विभक्ताः वर्तन्ते। अतः तेषां विषये, तत्प्रकरणानां विषये च अनुपदमेव तत्र अग्रे अग्रे ज्ञानं भविष्यति। ततः कथयति, किं कथयति?
अथापत्यादिविकारान्तार्थसाधारणाः प्रत्ययाः इति। एवं खलु? नाम आदौ अत्र लघुप्रकरणम् उच्यते। नाम तत्र यद्यपि अपत्याधिकारः एव तद्धितेषु प्रथमम् अवान्तरप्रकरणम् अपत्याधिकाराख्यम् इतः आरब्धमेव भवति, परन्तु तत्रापि सर्वसाधारणाः प्रत्ययाः ये वर्तन्ते, नाम अपत्याधिकारविकारान्तार्थसाधारणप्रत्ययाः ये वर्तन्ते ते आदौ अस्मिन् प्रकरणे उच्यन्ते इत्यर्थः। नाम तत्र अपत्यादिविकारान्तार्थ इति उक्तं। पश्यन्तु, नाम तत्र एते अर्थाः वर्तन्ते। अपत्यादयः अपि अर्थाः वर्तन्ते, विकारान्तादयः अपि अर्थाः वर्तन्ते। अपत्यादयः अर्थाः यथा तस्यापत्यं, तस्य अपत्यम् इत्यस्मिन् अर्थे तत्र प्रत्ययः भवति। एवमेव विकारः नाम यथा तस्य विकारः, एवं रीत्या तत्र एतादृशाः अर्थाः वर्तन्ते। तर्हि अत्र अपत्यादिविकारान्तार्थप्रत्ययः नाम अपत्यार्थेभ्यः आरभ्य तत्र विकारान्तार्थाः प्रत्ययाः प्रकृते नाम तद्धितप्रकरणे ये उक्ताः वर्तन्ते, तत्र ये सर्वसाधारणाः नाम साधारणप्रत्ययाः ये अपत्यादिषु अर्थेषु अपि उपयुज्यन्ते, अपि च विकारान्तार्थ नाम विकारान्ताः यत्र प्रत्ययाः उक्ताः तावत्पर्यन्तं तत्र ये केऽपि अर्थाः उक्ताः तेषु अर्थेषु ये सामान्येन प्रत्ययाः विधीयन्ते ते प्रत्ययाः अत्र उच्यमानाः वर्तन्ते इत्यर्थः। अतः अस्य लघुप्रकरणस्य नामान्तरम् इदमपि भवति यत् अपत्याधिकारविकारान्तार्थसाधारणप्रत्ययाः इत्यपि। अग्रे अस्य प्रकरणस्य समाप्तेः अथवा पठनसमये अपि समाप्तेः पूर्वं पठनसमयेपि यथा यथा अग्रे वयं पठिष्यामः एतस्य नामकरणस्य इतोपि स्वारस्यम् अस्माकं स्फुटं भविष्यति। यत् तद्धिताधिकारप्रकरणे सर्वादौ अपत्याधिकारविकारान्तार्थसाधारणप्रत्ययाः इति अस्य नामकरणं कुतः इत्यपि स्पष्टं भविष्यति। सद्यः बुद्धौ एवमेव स्थापनीयं, नाम तदेव अपत्यादयः ये अर्थाः उक्ताः वर्तन्ते, अपि च तदेव विकारान्ताः ये प्रत्ययाः सन्ति, नाम विकारार्थे ये प्रत्ययाः तत्र आरब्धाः वर्तन्ते तत्समाप्तिं यावत् विकारान्ताः इत्युक्तं, तत्समाप्तिं यावत् ये अर्थाः उक्ताः वर्तन्ते तेषु अर्थेषु साधारणप्रत्ययाः नाम येषां विभिन्नेषु अर्थेषु तत्र प्रवृत्तिः भवति तादृशाः साधारणप्रत्ययाः अत्र उच्यन्ते इति तद्धितप्रकरणस्य आरम्भे तत्र अतीव लघुप्रकरणम् एकम् उच्यते। अत्र च विद्यमानाः ये प्रत्ययाः वक्ष्यन्ते ते अग्रिमेषु प्रकरणेषु ये अर्थाः उक्ताः सन्ति तत्र साधारणतया सर्वत्र प्रवर्तन्ते इत्यर्थः। विशेषस्तु अग्रे अग्रे स्पष्टीभविष्यति। भवतु नाम इदानीं वयं तत्र तद्धितसम्बद्धेषु केषुचित् तत्र स्मरणीयेषु नियमेषु अपि बुद्धिं कुर्मः। तद्धितप्रत्ययः यः वर्तते वस्तुतः सः सुबन्तात् भवति। अत्रापि लौकिकविग्रहः भवति, ततः अलौकिकविग्रहः भवति, तदनन्तरम् अत्र तद्धितविषयिणी काचित् प्रक्रिया आरभ्यते। यथा उदाहरणाय तत्र दाशरथिः इति प्रयोगः साधनीयः यदि, तर्हि दशरथस्य अपत्यम् इति अत्र लौकिकविग्रहः भवति। तदनन्तरं दशरथस्य इति षष्ठ्यन्तं यद् वर्तते तस्मात् अत्र तद् अपत्यार्थकः प्रत्ययः भवति। यथा दशरथ ङस् ततश्च अपत्यार्थप्रत्ययः इञ्, दशरथ ङस् इञ्, इञः इ अवशिष्यते।
तर्हि अस्य एतावतः समुदायस्य प्रातिपदिकसंज्ञा भवति सुबोधातु प्रातिपदिकयो कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण। तद्धितान्तता वर्तते, अतः प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञायाः फलं किं? सुबोधातु प्रातिपदिकयोः इत्यनेन सुब्लुक् भवति। नाम अत्र यः ङस् अस्ति तस्य लुक् भवति। तर्हि दशरथ इति अवशिष्यते। तदनन्तरम् आदिवृद्धिः भवति, अथवा अन्यानि तत्सम्बद्धकार्याणि तत्र भवन्ति। दाशरथिः इत्यादयः प्रयोगाः साध्यन्ते। अतः एषापि काचित् तद्धित प्रयोगव्यवस्था अस्माभिः आदौ बुद्धौ स्थापनीया। नाम तद्धितप्रयोगाणां सिद्ध्यर्थं या व्यवस्था वर्तते सा अस्माभिः बुद्धौ स्थापनीया। अग्रे अत्र स्पष्टता इतोपि अस्माकं भविष्यति। अस्तु, एवं तर्हि वयं प्रथमं सूत्रम् अधुना पठामः। प्रथमस्य सूत्रस्य अधुना आरम्भं कुर्मः। प्रथमं सूत्रं भवति तत्र यद्यपि तद्धिताः इति अष्टाध्यायीक्रमं यदि पश्यामः, तत्र तद्धिताः एतदनन्तरं केचन स्त्रीप्रत्ययविधायकानि अपि सूत्राणि तत्र पठितानि सन्ति। यथा स्त्रीप्रत्ययप्रकरणे अस्माभिः तानि पठितानि। यथा तत्र यूनस्तिः इति वर्तते खलु। तत् किमर्थं तद्धिताधिकारे पठितम् इति तु अस्माभिः पूर्वं स्पष्टीकृतमेव स्त्रीप्रत्ययप्रकरणे। ततः अग्रे सूत्राणि एवं भवन्ति कानिचन। अणियोरनार्षयोर्ग्रूपोत्तमयोः ष्यङ्गोत्रे, ततः गोत्रावयवात् क्रौड्यादिभ्यश्च दैवयज्ञेशौचिवृक्षिसात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्याम् इति इमानि सूत्राणि मध्ये सन्ति। तदनन्तरं तत्र उच्यते समर्थानां प्रथमाद्वा। इतः वस्तुतः तद्धितस्य विषयः आरब्धः भवति। अतः वयम् अत्र प्रथमतया सूत्रं पठिष्यामः। समर्थानां प्रथमाद्वा इति। अस्य सूत्रस्य अवगमनम् अतीव मुख्यं वर्तते। यतोहि अग्रे तद्धितस्य महती काचित् व्यवस्था या अस्माभिः पठिष्यते, तस्याः व्यवस्थायाः परिज्ञानाय अस्य अधिकारसूत्रस्य ज्ञानम् अतीव आवश्यकं वर्तते। आम्, इतः पूर्वं यानि सूत्राणि वर्तन्ते तानि मया उक्तानि एव। कानिचन पठितानि सन्ति, कानिचन पठिष्यन्ते। यूनस्ति इति यथा पठितं वर्तते, अन्यानि तत्र दैवयज्ञशौचि वृक्षि इत्यादि पर्यन्तानि तानि अग्रे अस्माभिः पठिष्यन्ते। भवतु। आम्, तर्हि समर्थानां प्रथमाद्वा इति सूत्रं पठनीयं। तस्य पदपरिचयः ज्ञातव्यः। समर्थानाम् इति षष्ठीविभक्तेः एकवचनं भवति। प्रथमात् इति पञ्चमीविभक्तेः एकवचनं भवति। वा इति तत्र अव्ययपदं भवति। एवं किल? तत्र तद्धिताः इति अनुवर्तनम् अस्ति एव, सर्वत्र अग्रे भविष्यति एव। पञ्चमाध्यायपरिसमाप्तिं यावदपि भविष्यत्येव। अतः अत्र विशिष्य अन्यस्य पदस्य अनुवर्तनस्य अपेक्षा नास्ति। तद्धिताः इति विहाय। अतः अस्य तत्र व्याख्याने साक्षात् वयं प्रविशामः। व्याख्याता कथयति, तदेवं समासप्रपञ्चं निरूप्य तद्धितप्रकरणम् आरभते इति। नाम समासप्रपञ्चं समग्रमपि निरूप्य तद्धितप्रकरणस्य आरम्भं करोति इत्यर्थः। समर्थानां प्रथमाद्वा इति।
अग्रे कथयति विधेयस्य अदर्शनात् अदर्शनात् नायं स्वतन्त्रविधिः इति मत्वा आह। नाम अत्र विधेयः कोऽपि न दृश्यमानः वर्तते सूत्रे। समर्थानां प्रथमाद्वा इति एतत् सूत्रश्रवणेन नाम कस्यचित् स्थाने कस्यचित् विधानं कर्तव्यम् अथवा कस्माच्चित् प्रातिपदिकाद् वा कस्यचित् प्रत्ययादिकस्य विधानं तत्र कर्तव्यम् इति अत्र दर्शनं न जायमानं वर्तते क्व सूत्रे। यथा इको यणचि इकः स्थाने यण स्यात् इति तर्हि इक् इति स्थाने वर्तते, तस्य स्थाने कः विधीयते, विधेयः कः वर्तते इति चेत् यण् तत्र विधेयः वर्तते। अतः तादृशः विधेयः अत्र न खलु दृश्यमानः वर्तते, अतः अयं स्वतन्त्रविधिः नास्ति इति। नाम तत्र कस्मिंश्चित् एकस्मिन् स्थाने विशिष्टं प्रयोगम् आदाय अथवा विशिष्टं प्रयोजनम् आदाय स्वातन्त्र्येण क्वचित् पठितः एषः विधिः नास्ति, अपि तु एषः तु विधिः यः आरब्धः वर्तते सः तु सर्वत्र सम्बद्धः भविष्यति। अतः निश्चयेन एषः कश्चन तत्र अधिकारः वर्तते। अतः इति एतादृशीं मतिं कृत्वा आह कथयति। कः ग्रन्थकारः किं कथयति? इदं पदत्रयम् अधिक्रियते इति। नाम एतत् पदत्रयं यद् वर्तते समर्थानां प्रथमात् वा। अग्रे कथयति स्वरितत्वप्रतिज्ञाबलात् इति भावः। स्वरितेनाधिकारः इति अस्माभिः पठितं खलु। अतः अत्र स्वरितत्वं वर्तते, ज्ञायते। पाणिनीयशिष्यपारम्पर्येण अस्माभिः ज्ञायते यद् अत्र समर्थानां प्रथमाद् वा इति अत्र अनयोः येषां पदानां स्वरितत्वं वर्तते। स्वरितेन च पाणिन्याः अष्टाध्याय्याम् अधिकारः ज्ञातव्यः इति वयं स्वरितेनाधिकारः इति सूत्रपठनवेलायां विषयं स्पष्टीकृतवन्तः एव स्मः। समीचीनम्। अग्रे कथयति अधिकारस्य उत्तरावधिमाः इति। नाम अधिकारः क्व यावत् गच्छति, अधिकारस्य आरम्भावधिः एषः। नाम इतः आरभ्यते समर्थानां प्रथमाद्वा इति अधिकारः, परन्तु क्व यावत् अस्य उत्तरावधिः कः? नाम क्व यावत् अस्य अधिकारः भवति इति चेत् तत् कथयति अग्रे प्राग्दिश इति यावदिति। उक्तं खलु मूले प्राग्दिशः इति यावत् सूत्रं भवति प्राग्दिशो विभक्तिः इति। पञ्चमाध्यायस्य तत्र तृतीयपादस्य प्रथमं सूत्रं भवति किं प्राग्दिशो विभक्तिः इति। ततः पूर्वं तत्सूत्रं यावत् इति उच्यते। तदेव व्याख्याता कथयति प्राग्दिशो विभक्तिः इति सूत्रम् उत्तरावधिः इत्यर्थः। नाम तावत्पर्यन्तम् अयमधिकारः नाम एतत् पदत्रयम् अधिक्रियते किं समर्थानां प्रथमाद्वा इति। ततश्च अग्रे पदत्रयस्य गमनं न भवति। समर्थानां प्रथमाद्वा इति तावत्पर्यन्तमेव वर्तते, वा तु ततः अपि अग्रे गच्छति इति अग्रे वक्ष्यते। तत्रैव वक्ष्यते यत्र तत्र वयं प्राग्दिशो विभक्तिः इति सूत्रं पठिष्यामः। तद्धितेषु प्राग्दिशीयप्रकरणमेकम् अग्रे पठिष्यते। तत्र कथयिष्यते, मूले स्वयमेव कथयिष्यति समर्थानाम् इति प्रथमात् इति च निवृत्तं वा इति अनुवर्तते एव, ततः परं वा इत्यस्य अनुवर्तनं तु भविष्यत्येव इति। अग्रे किं कथयति? समर्थानाम् इति निर्धारणषष्ठी इति। निर्धारणषष्ठी च अस्माभिः पठिता। यतश्च निर्धारणम् एवं किल।
अतः अत्रापि निर्धारणषष्ठी वर्तते, नाम समर्थाः, तत्र समर्थानि यानि सन्ति पदानि अथवा समर्थाः सन्ति ये शब्दाः तेषु इत्यर्थः। एवं किल। प्राथम्यं च तस्यापत्यम् इत्यादितः इत्यादि तत्तत्सूत्रेषु प्रथमोच्चारितम् इति। एवं खलु। नाम प्रथमाद्वा तत्र समर्थ अत्र समर्थानाम् इत्यत्र समर्थपदविषये तु समर्थशब्दविषये तु इतोपि अग्रे वक्ष्यते, परन्तु ततः पूर्वं प्राथम्यम् इत्यस्यापि स्पष्टीकरणं कुर्वन् वर्तते। नाम प्रथमात्, नाम कः प्रथमः, नाम एतेन सूत्रेण किमुच्यमानं वर्तते, अग्रे ये तद्धितप्रत्ययाः भविष्यन्ति ते तद्धितप्रत्ययाः कस्मात् भविष्यन्ति इति तत्र अधिकारः क्रियमाणः वर्तते स्पष्टतार्थं। तत्र समर्थाः ये वर्तन्ते तेषु समर्थेषु यः प्रथमः वर्तते तस्मात् विकल्पेन तद्धितप्रत्ययाः भवन्ति इत्यर्थः। समीचीनं। तत्र उदाहरणाय वदामि। उदाहरणं यद् मया आरब्धमेव आसीत्, किमपि स्वीकर्तुं शक्यते। वसुदेवस्य अपत्यं वासुदेवः अथवा दशरथस्य अपत्यं दाशरथिः इति। वसुदेवस्य अपत्यं वासुदेवः इति स्वीकुर्वन्तु। एवं खलु। तत्र तस्यापत्यम् इत्यनेन अपत्यार्थे अणप्रत्ययः विधीयते। नाम इत्यस्मिन् अर्थे केनचन सूत्रेण अणप्रत्ययः विधीयते, तदग्रे ज्ञास्यते, तत्सूत्रमपि पठिष्यामः। तर्हि तस्यापत्यम् इत्यत्र सूत्रे यत् प्रथमतया उच्चारितम्, अत्र एतां पङ्क्तिं प्रति अपि अवधानं यच्छन्तु। या पङ्क्तिः अत्र व्याख्यात्रा उक्ता का, प्राथम्यं च तस्यापत्यम् इत्यादि तत्तत्सूत्रेषु प्रथमोच्चारितत्वम् इति। कुतः प्राथम्यस्य चर्चा जायमाना वर्तते? यतः सूत्रे समर्थानां प्रथमाद्वा सूत्रे प्रथमात् इत्युक्तं। तर्हि प्रथमपदार्थः कथं ज्ञातव्यः इति तत्र स्पष्टता अत्रैव अस्माभिः कर्तव्या, अग्रे भ्रमः यथा न स्यात् तथा। एवं तर्हि किं कथयति? तस्यापत्यम् इत्यादि तत्तत्सूत्रेषु, सर्वत्रापि प्रथमोच्चारितत्वमेव इति। नाम तस्यापत्यम् इति सूत्रम् अस्ति, तत्र प्रथमतया किं पदमुच्चारितम्? अपत्यं वा तस्य वा इति चेत् तस्य इति पदमेव तत्र प्रथमतया उच्चारितं। तर्हि उदाहरणे अपि तन्निर्दिष्टः यः शब्दः तस्मादेव तत्र प्रत्ययः भवति इत्यर्थः। अस्तु, उदाहरणं किं वर्तते? वसुदेवस्य अपत्यम् इति उदाहरणम् इति विग्रहः अस्माभिः स्वीकृतः वर्तते। तर्हि तत्र सूत्रे प्रथमं पदं किं वर्तते इति चेत् तस्य। तत्पदं कस्यां विभक्तौ वर्तते इति चेत् षष्ठ्यां विभक्तौ वर्तते। समीचीनं। षष्ठ्यां विभक्तौ वर्तते, अतः तेन षष्ठ्यन्तेन विग्रहे यस्य निर्देशः क्रियमाणः वर्तते सः तत्र प्रथमत्वेन परिगणितः भविष्यति। नाम सूत्रे विद्यमानेन प्रथमेन पदेन विग्रहे विद्यमानेषु पदेषु यस्य निर्देशः क्रियते सः प्रथमः। एतादृशी निर्देशव्यवस्था भवद्भिः साक्षात् एवं न, परन्तु एतादृशी निर्देशव्यवस्था भवद्भिः समासप्रकरणे पठिता आसीत् अथवा अस्माभिः पठिता आसीत्। समासे प्रथमानिर्दिष्टं समासे उपसर्जनं, प्रथमतया यत् तत्र समासे प्रथमान्तं यत् तेन यस्य निर्देशः क्रियते सः तत् उपसर्जनसंज्ञकं भवति। यथा अव्ययं विभक्ति इत्यत्र अव्ययम् इति प्रथमान्तं, तत्र उपकृष्णम् इत्यत्र उप इत्यस्य निर्देशः भवति, अतः उपसर्जनत्वात् तस्य पूर्वनिपातः भवति। अत्र तादृशमेव, परन्तु किञ्चित् भेदः अस्ति।
अत्र प्रथमान्तं पदं नापेक्षितं, परन्तु येन तत्र तद्धितप्रत्ययविधानं क्रियमाणं वर्तते सूत्रेण, तस्मिन् सूत्रे यत् प्रथमं पदं भवति तत् कस्यामपि विभक्तौ भवतु नाम। यथा तस्यापत्यम् इति सूत्रम् अस्ति, अस्मिन् सूत्रे पाणिनिना रचिते अस्मिन् सूत्रे प्रथमं पदं तस्य इति वर्तते। अतः तेन यन्निर्दिष्टं केषु समर्थेषु, समर्थानि अत्र कानि वर्तन्ते पदानि, तदेव तस्य वसुदेवस्य अपत्यम् इति एतत् पदद्वयं समर्थं वर्तते। अतः येषु समर्थेषु अपि, समर्थानामिति निर्धारणषष्ठी खलु श्रुता, येषु समर्थेषु अपि सामर्थ्यञ्च नाम किम् इत्यपि अस्माकं सामान्येन ज्ञानम् अस्ति एव। समर्थः पदविधिः इत्यत्र अस्माभिः पठितम् अस्ति एव, समीचीनम्। अतः येषु समर्थेषु अपि प्रथमं नाम सूत्रे विद्यमानेन प्रथमेन पदेन यस्य निर्देशः क्रियते, कस्य निर्देशः क्रियते इति कथं ज्ञातव्यम् इति चेत्, तत्र प्रथमं पदं यस्यां विभक्तौ वर्तते, एवं किल, तस्यामेव विभक्तौ येषु समर्थेषु यत् पदं वर्तते तत् प्रथमं भवति। यथा तस्य अपत्यम् इत्यत्र प्रथमं पदं तस्य, तच्च षष्ठ्यन्तम्। अतः विग्रहे अपि यत् षष्ठ्यन्तं वर्तते तस्य षष्ठ्यन्तस्य एव तत्र ग्रहणं भवति इत्यर्थः। अतः तस्य अपत्यम् इत्यनयोः प्रथमं किम् इति चेत् षष्ठ्यन्तं तस्य इत्येव। क्षन्तव्यं, वसुदेवस्य अपत्यम् इत्यत्र प्रथमं पदं किं वर्तते इति चेत् वसुदेवस्य इत्येव इति षष्ठ्यन्तम् एव तत्र प्रथमं पदं भवति। कुतः? यतः सूत्रे विद्यमानेन प्रथमं यत् पदं वर्तते षष्ठ्यन्तं, तेन अस्य निर्देशः क्रियमाणः वर्तते। अतः एवं किल। एवं किञ्च तत्र पक्षे नाम वसुदेवस्य अपत्यम् इदानीं भवन्तः एवं वक्तुं शक्नुयुः, वसुदेवस्य अपत्यम् इति वसुदेवस्य अपत्यम् एवमेव विग्रहः वक्तुं शक्यते इति तु नास्ति खलु। अपत्यं वसुदेवस्य इत्यपि खलु वक्तुं शक्नुमः। यदा अपत्यं वसुदेवस्य एवं रीत्या विग्रहं वदामः तर्हि तु प्रथमं पदं विग्रहे तत्र अपत्यम् इति दृश्यते खलु। अपत्यं वसुदेवस्य, अपत्यमिति प्रथमं पदं दृश्यते, सत्यं दृश्यते, तथापि यदि वाक्यं वयम् एवं वदामः अपत्यं वसुदेवस्य, तथापि अपत्यम् इति प्रथमं पदं न भवति अत्र। कुतः? यतः सूत्रे विद्यमानं यत् पदं वर्तते प्रथमं तस्य, तेन यस्य निर्देशः क्रियते अथवा तेन सह यस्य सम्बन्धः वर्तते तत्तु वसुदेवस्य इत्येव वर्तते। तद् विग्रहे भवन्तः पूर्वं लिखन्तु अनन्तरं वा लिखन्तु, सूत्रे विद्यमानेन प्रथमपदेन यस्य निर्देशः क्रियते तदेव प्रथमान्तम्। अतः अपत्यं वसुदेवस्य इति लिखामश्चेदपि, क्षन्तव्य, प्रथमान्तं न, तदेव प्रथमम् इति। अतः अपत्यं वसुदेवस्य इति लिखामश्चेदपि तत्र प्रथमं पदं वसुदेवस्य इत्येव। किमर्थमेषा व्यवस्था? एषा व्यवस्था एतदर्थं नाम तस्मादेव तद्धितप्रत्ययः भवतु इति। किमुक्तं? समर्थानां प्रथमात् वा इत्युक्तम्। एवं किल। अपत्यं वसुदेवस्य अथवा वसुदेवस्य अपत्यम् इत्युक्ते सति तत्र अपत्यार्थे यः प्रत्ययः उक्तः अण्, सः अपत्य इति शब्दात् न भवतु, परन्तु वसुदेव इत्यस्मात् शब्दादेव भवतु। एतदर्थम् अस्य अधिकारस्य अपेक्षा वर्तते। अन्याः अपि अपेक्षाः सन्ति, वक्ष्यन्ते, परन्तु जागरूकतया एकैकोऽपि विषयः अत्र स्पष्टीकर्तव्यः। यथा अयम् आधारभूतः सिद्धान्तः वर्तते तद्धितस्य। अतः तद् अत्रैव स्पष्टीकृत्य ततः परम् इतोपि विषयः सरलः भविष्यति इत्यर्थः। अस्तु, एवं तर्हि अस्माभिः ज्ञातं यत् सूत्रे यत् प्रथमोच्चारितं पदं वर्तते
तेन प्रथमोच्चारितेन पदेन विग्रहावस्थायां यन्निर्दिश्यते तस्य तत्र प्रथमत्वं भवति, तत् प्रथमं पदं भवति। तस्मादेव च प्रथमात् पदात् तत्र प्रत्ययः भवति। अतः वयं तस्य वसुदेवस्य अपत्यम् इत्युक्ते सति वा अथवा अपत्यं वसुदेवस्य इत्युक्ते सति वा वसुदेवस्य इति षष्ठ्यन्तादेव तत्र तद्धितप्रत्ययं करिष्यामः। अतः वसुदेव ङस् अण् इति अग्रे स्थितिः भविष्यति। तदनन्तरं प्रातिपदिकसंज्ञा सुब्लुक् वसुदेव अण् आदिवृद्धिः वासुदेव अण् व इत्यत्र वकारोत्तरवर्ती अकारलोपः वासुदेव वासुदेवा सुसस्यऋत्वे विसर्गे सति वासुदेवः इति प्रयोगः सिद्ध्यति। एवमेव अग्रे सर्वत्र अत्र ज्ञातव्यं। समीचीनं। कुतः पूर्वं प्राग्दिशो विभक्तिः इति पञ्चमाध्यायस्य तृतीयपादस्य प्रथमं यत् सूत्रं ततः पूर्वं एषा व्यवस्था वर्तते। ततः अग्रे एषा व्यवस्था कुतः नास्ति तत्रैव स्पष्टी भविष्यति। वा इत्यस्य तु अग्रे अनुवर्तनं ततः अपि अग्रे भविष्यत्येव। एवं खलु? तर्हि पुनः पश्यन्तु पङ्क्तिं। प्राथम्यं च तस्यापत्यम् इत्यादि तत्तत्सूत्रेषु प्रथमोच्चारितत्वं समर्थानां मध्ये प्रथमोच्चारितात् इत्यर्थः इति। एवं खलु? तच्च मया उक्तं तदेव तस्य वसुदेवस्य अपत्यम् इति पदद्वयं तत्र सामर्थ्यं भजते, सामर्थ्यं तत्र वर्तते इत्यर्थः। एवं किल? सामर्थ्याभावः कदा स्यात् इति चेत् भार्या वसुदेवस्य अपत्यं दशरथस्य। एवं किल? समर्थः पदविधिः एतादृशः विचारः कृतः अस्ति विस्तरेण, अतः भवतां क्लेशो न स्यात् इति अहं भावयामि। नाम भार्या वसुदेवस्य अपत्यं दशरथस्य इति यदि कथयामः तर्हि अस्मिन् वाक्ये वसुदेवस्य अपत्यम् अनयोः सामर्थ्यं न भवति। अनयोः सामर्थ्यं न भवति। कुतः? वसुदेवस्य अन्वयः अथवा सम्बन्धः क्व वर्तते? भार्यायाम्। अपत्यमित्यस्य सम्बन्धः अथवा अन्वयः क्व वर्तते? दशरथे। अतः अनयोः अन्यत्र अन्वयवशात् योग्यता नश्यति। अतः अत्र वयं वसुदेवशब्दात् अपत्यार्थकं प्रत्ययं कर्तुं न शक्नुमः। यदि कुर्मः तर्हि वाक्यं कथं स्यात्? भार्या वासुदेवः दशरथस्य। अपत्यं तु न स्थास्यति, यतः सः तु अर्थभूतः तर्हि गृहीतो भविष्यति। भार्या वासुदेवः दशरथस्य। वाक्यस्य स्वरूपमेव नङ्क्ष्यति, बोधः एव न भविष्यति, अनिष्टता एव लप्स्यते। अतः सामर्थ्यं यत्र तत्रैव, नाम समर्थेषु अपि यत् प्रथमं च किं ग्राह्यम् इति अस्माभिः स्पष्टता कृता एव। अतः यदि वाक्यम् इत्थमुच्यते वसुदेवस्य अपत्यं तत्रैव सामर्थ्यं वर्तते। वाक्यं यदि एवमुच्यते भार्या वसुदेवस्य अपत्यं दशरथस्य, तत्र वसुदेवस्य अपत्यम् इत्यनयोः सामर्थ्यं नास्ति। परन्तु वाक्यं यदि एवमेव उच्यते वसुदेवस्य अपत्यम्, अन्यानि पदानि न सन्ति अत्र, तर्हि तत्र सामर्थ्यं वर्तते। सामर्थ्यञ्च किम् इति अस्माभिः विस्तरेण पूर्वं पठितं वर्तते, परन्तु अत्रापि सामर्थ्यमादाय चर्चा भविष्यति, अग्रे विशिष्टा चर्चा भविष्यति। अतः ये विषयाः पठिताः, ये च पठ्यमानाः वर्तन्ते अधुना, तत्र पौर्वापर्यसम्बन्धं संस्थाप्य अत्र तद्धितप्रकरणे प्रवेशात् पूर्वं, यद्यपि प्रवेशः जायमानः एव वर्तते, प्रवेशात् पूर्वं यः आधारः अस्ति तदर्थं सः सुदृढतया बुद्धौ स्थापनीयः। समीचीनम्।
उक्तं किमुक्तं समर्थानां मध्ये प्रथमोच्चारितात् इत्यर्थः। तर्हि वसुदेवस्य अपत्यम् एतत् पदद्वयं समर्थं वर्तते। अतः अनयोः मध्ये अपि प्रथमतया यदुच्चार्यते किं वसुदेवस्य ततः तत्र प्रत्ययः भवति इत्यर्थः। समीचीनम्। प्रथमत्वञ्च कथं नाम अपत्यं वसुदेवस्य इत्युक्ते सत्यपि वसुदेवस्य एव प्रथमत्वञ्च कथम् इति अस्माभिः उक्तमेव। नाम सूत्रे प्रथमोच्चारितेन पदेन निर्दिश्यते विग्रहे यत् तस्य तत्र प्रथमत्वं स्वीक्रियते। निर्देशाय च सूत्रे विद्यमाना विभक्तिः ग्राह्या। समीचीनं। यथा तस्यापत्यमित्यत्र तस्य इति प्रथमे पदे षष्ठी वर्तते, अथ विग्रहे अपि षष्ठी यत्र वर्तते, यस्मिन् पदे वर्तते तत्प्रथमं तावदेव इत्येव अस्माभिः अग्रे बुद्धिः कर्तव्या। समीचीनम्। अग्रे कथयति समर्थात् प्रथमाद्वा इति सुवचम् इति कथयति। इति व्याख्याता कथयति। नाम समर्थानामिति बहुवचनस्य अपेक्षा नास्ति, समर्थात् प्रथमात् वा इत्यपि कथयति यदि, तर्हि अपि तत्र कार्यं प्रचलति। यतो हि तत्र एकस्मिन् समये एकस्मादेव समर्थात् तत्र प्रत्ययः खलु कर्तव्यः वा न वा? एकस्मादेव समर्थात् तद्धितप्रत्ययः कर्तव्यः। समर्थद्वयात् वा अथवा बहुभ्यः वा तद्धितप्रत्ययः न भवति इति कृत्वा समर्थात् प्रथमात् वा इति कथयति यदि, तर्हि अपि प्रचलति, लाघवञ्च भवति। अतः इदमेव सुवचं कर्तव्यम् इति कथयति। परन्तु केचन अत्र बहुवचनस्य महत्त्वं प्रतिपादयन्ति, तथा नास्ति इति। अतः बहुवचनं यत् प्रयुक्तं किं समर्थानां तद्विषये अपि अग्रे कथयति। किं कथयति? केचित्तु बहुवचनबलात् अनेकसमर्थसमवाये एव अस्य प्रवृत्तिः। एवं खलु? नाम बहुवचनं कुतः? बहुवचनमिति एतदर्थं यत् अनेकसमर्थसमवाये नाम अनेकस्य समर्थस्य पदस्य यत्र समवायः वर्तते, समूहः वर्तते, तत्रैव अस्य प्रवृत्तिः भवति। कस्य प्रवृत्तिः भवति? नाम अस्य अधिकारस्य प्रवृत्तिः भवति इत्यर्थः। अथवा तद्धितस्य प्रवृत्तिः तत्रैव भवति इत्यर्थः। एवं खलु? अयमधिकारः अथवा इदमधिकारसूत्रं किमर्थं वर्तते? तद्धितप्रत्ययस्य प्रवृत्तिः कदा च कर्तव्या वर्तते, तत्र कः नियमः वर्तते इति एतदर्थं खलु इदं सूत्रम् आरभ्यते। अतः नाम बहुवचनबलात् अनेकसमर्थसमवाये एव अस्य सूत्रस्य प्रवृत्तिः भवति इति, न एकः अनेकः। यथा वसुदेवस्य अपत्यम्, अत्र एकः एव समर्थः नास्ति अथवा एकमेव समर्थं नास्ति, अत्र अनेकं वर्तते। नाम द्वयोः अपि अनेकत्वं भवति एव, न एकः अनेकः। अतः वसुदेवस्य अपत्यम् इति द्वयोः समवाये सत्येव तत्र नाम समर्थात् नाम प्रथमात् तत्र तद्धितप्रत्ययः भवतु इति एतदर्थं तत्र समर्थानाम् इति बहुत्वप्रयोगः कृतः इति। कदाचित् त्रयः अपि भवितुम् अर्हन्ति, तदग्रे द्रष्टव्यं। तादृशम् उदाहरणानि आगच्छेयुः। नाम तानि समर्थपदानि त्रीणि अपि कदाचित् भवेयुः तादृश अर्थानुरोधेन, तदग्रे द्रक्ष्यते। एवं किल? तर्हि कुतः एवमुच्यते? अग्रे कथयति। एवञ्च प्राग्दिशः इत्यादिषु, प्राग्दिशो विभक्तिः इति, ततः अग्रे स्वार्थिकप्रत्यय अवधिषु नास्य प्रवृत्तिरिति लभ्यते इत्याहुः इति। नाम केचन एवं कथयन्ति, नाम प्राग्दिशो विभक्तिः इत्यतः अग्रे स्वार्थे प्रत्ययाः वक्ष्यन्ते। एवं किल? यथा अतिशायने तमविष्ठनौ इति। एवं किल? नाम यथा
तत्र अतिशायने बहूनि उदाहरणानि अस्माभिः श्रूयन्ते दृश्यन्ते पूर्वं विचाराः च प्रवृत्ताः वर्तते। कञ्चन एकम् उदाहरणं स्वीकृत्य वक्तुं शक्नुमः। यथा धूर्ततमः, धूर्तः, धूर्ततमः। नाम धूर्तशब्दस्य यः स्वस्य अर्थः वर्तते तत्रैव किञ्चित् अर्थं योजयित्वा, नाम धूर्तशब्दस्य स्वस्य एव तत्र अर्थविशेषः उच्यते। अतः स्वार्थिकाः ते प्रत्ययाः भवन्ति। अथवा तत्र प्राग्दिशो विभक्तिः इत्यत्र ये ये प्रत्ययाः उक्ताः ते च, एवं किल। नाम तत्र स्वार्थिकाः नाम प्रातिपदिकस्य स्वस्य यः अर्थः तस्मिन् अर्थे एव तत्र प्रत्ययाः भवन्ति इत्यर्थः, एवं किल। अतः किं कथयति, केचित् तु बहुवचनबलात् अनेकसमर्थसमवाये एव अस्य प्रवृत्तिः, तदनन्तरम् एवञ्च प्राग्दिशः इत्यादिषु नाम प्राग्दिशो विभक्तिः इत्यतः आरभ्य ये स्वार्थिकप्रत्ययाः उक्ताः वर्तन्ते, स्वार्थिकप्रत्ययविधिषु नास्य प्रवृत्तिः, नाम अस्य प्रवृत्तिः तत्र न भवति। कस्य? समर्थानां प्रथमात्। यतः तत्र तु स्वार्थे खलु प्रत्ययः विधातव्यः। अतः नाम यत् सुबन्तं वर्तते अथवा यत् प्रातिपदिकं तत्र वर्तते तस्य स्वस्य यः अर्थः तस्मिन् एव अर्थे तत्र प्रत्ययः विधीयते। अतः तस्य स्वस्य एव अर्थे प्रत्ययः खलु विधातव्यः, तर्हि अन्यस्य तत्र अपेक्षा एव न भवति। पदान्तरस्य कस्यचित् समर्थस्य अन्यस्य तत्र अपेक्षा एव न भवति। यथा अत्र अस्ति क्व ततः पूर्वं वसुदेवस्य अपत्यम्। अत्र वसुदेव इति शब्दस्य यः अर्थः तस्मिन्नेव अर्थे अत्र अणादयः न क्रियमाणाः वर्तन्ते खलु। अत्र तु वसुदेवस्य अपत्यम् इत्यस्मिन् अर्थे तत्र अणप्रत्ययः क्रियते, अतः वासुदेवः इति रूपं सिद्ध्यति। प्राग्दिशो विभक्तिः इत्यतः तु नाम तत्र तु स्वार्थे एव प्रत्ययः विधीयते। नाम धूर्त इति शब्दात् तमप्रत्ययः कृतः यदि धूर्ततमः, तर्हि सः धूर्ततमः कः? सः धूर्तः एव। धूर्ततमः धूर्तस्य अपत्यं वा अथवा तस्य सम्बन्धी कश्चन अन्यः वा इति तत्र अर्थः न भवति। आम्, किञ्चित् आधिक्येन धूर्तः, परन्तु अस्ति तु सः एव खलु। अतः एतादृश स्वार्थिकप्रत्ययाः ये अग्रे पठनीयाः वर्तन्ते तत्र समर्थानां प्रथमात् इत्यस्य प्रवृत्तिः न भवति। कुतः? यतः स्वस्य एव अर्थः स्वार्थः, तस्मिन् स्वार्थे एव तत्र प्रत्ययाः विधीयन्ते। तर्हि तत्र एकमेव प्रातिपदिकं भवति, अन्यस्य प्रातिपदिकस्य तत्र उपस्थितिरेव न भवति इति कृत्वा तत्र अनयोः पदयोः प्रयोजनं नास्ति। अतः तदेव किम् उक्तवान्, पङ्क्तिं पुनः पश्यन्तु। नाम केचित् बहुवचनबलात्, नाम बहुवचनम् अत्र प्रयुक्तं, तद्बलात् एतं सिद्धान्तम् आविष्कुर्वन्ति अथवा एतं सिद्धान्तं प्रतिपादयन्ति। कं सिद्धान्तं प्रतिपादयन्ति? नाम अनेकसमर्थसमवाये एव अस्य प्रवृत्तिः भवति इति। यथा वसुदेवस्य अपत्यं, तत्रैव अस्य प्रवृत्तिः भवति। तत्रैव तयोः समर्थयोः अथवा तेषु समर्थेषु यत् प्रथमोच्चारितं तेन यन्निर्दिष्टं तस्मादेव प्रत्ययः भवति। स्वार्थे यत्र प्रत्ययः कर्तव्यः वर्तते तत्र तु एकमेव प्रातिपदिकं भवति, बहुनां तत्र अपेक्षा एव नास्ति। अतः तत्र अनयोः पदयोः कयोः समर्थानां प्रथमात् इत्यनयोः तत्र प्रवृत्तिः न भवति इति एतद् ज्ञापयितुं तत्र बहुवचनम् अत्र प्रयुक्तम्। अन्यथा समर्थात् प्रथमाद् वा इत्यनेन अपि तत्र कार्यं सिद्ध्यति स्म इत्यर्थः। एवं किल। तदेव अग्रे उक्तवान्। एवञ्च प्राग्दिशः इत्यादि स्वार्थिकप्रत्ययविधिषु नास्य प्रवृत्तिरिति लभ्यते इत्याहुः। नाम अस्य कस्य? समर्थानां प्रथमात् इत्यस्य तत्र प्रवृत्तिः नास्ति। अयञ्च सिद्धान्तः अत्र समर्थानाम् इति बहुवचन आश्रयेण साध्यते इत्यर्थः। समीचीनम्।
अग्रे किं कथयति तद् इदानीं द्रक्ष्यामः। ननु सुबन्तात् तद्धितोत्पत्तेः वक्ष्यमाणत्वेन, नाम तद्धितोत्पत्तिः सुबन्तादेव भवति इति वक्ष्यते। तद्धितविधीनां पदविधितया, एवं खलु, तद्धितविधिः अपि पदविधिः एव वर्तते खलु। कस्मात् विधीयते? सुबन्तात् विधीयते। सुबन्तं किं वर्तते? पदं वर्तते। कुतः वर्तते? सुप्तिङन्तं पदम् इति पठितं पूर्वं, वा न वा? कथयति तद्धितविधीनां पदविधितया समर्थः पदविधिः इति परिभाषया एव सामर्थ्यलाभात् इह समर्थग्रहणं व्यर्थं, वा न वा? तद्धितविधिः अपि पदसम्बन्धी विधिरेव खलु वर्तते, पदसम्बद्धः विधिरेव खलु वर्तते। अतः समर्थः पदविधिः इति पूर्वं नियमः कृत एव वर्तते खलु, एवं वा न वा? अतः समर्थः पदविधिः इति या परिभाषा पूर्वं पठिता तया एव अत्र एकार्थीभावरूपसामर्थ्यलाभः भवति खलु। समर्थः पदविधिः इत्यत्र सामर्थ्यं पठितं खलु, व्यपेक्षासामर्थ्यम् एकार्थीभावसामर्थ्यं च। समासारम्भे पठितमासीत् किल, तत्र समासे तदेव एकार्थीभावप्रकटनम् अपि सम्भवति। नाम एकार्थीभावत्वं सम्पद्यते। कुतः? सामर्थ्यवशात्। स च कः? तच्च किं सामर्थ्यम्? एकार्थीभावसामर्थ्यम्। अत्रापि तादृशः एव एकार्थीभावः क्रियते, वा न वा? तद्धितेषु अपि वसुदेवस्य अपत्यम् इति उभयोः अपि पदयोः काञ्चित् विशिष्टां व्यवस्थां विधाय वासुदेवः कश्चन एकः अर्थः खलु सर्वान्ते अस्माकं पुरतः उपस्थितः भवति। आम्, एषः जनः यः वर्तते सः वसुदेवस्य पुत्रः वर्तते। कः? वासुदेवः इति। अत्रापि एकार्थीभावस्य एव खलु तत्र सिद्धिः कर्तव्या इति उद्देश्यम्, एवं खलु। तर्हि तादृशः एकार्थीभावस्तु समर्थस्य पदविधिः इत्यनयैव परिभाषया लभ्यते खलु। किमर्थं तत्र समर्थानां प्रथमाद्वा इत्यत्र समर्थानाम् इति वक्तव्यं? प्रथमाद्वा इति उच्चार्यते यदि पर्याप्तं नास्ति वा? पर्याप्तं स्यादेव खलु। अतः अत्र समर्थग्रहणं नाम समर्थानाम् इति पदग्रहणं व्यर्थम् इत्यत आह। नाम व्यर्थं नास्ति, प्रयोजनम् अस्ति। अतः अत्र उच्यते। इदानीम् अग्रिमं यद्विवरणं वर्तते, नाम प्रकृते समर्थानाम् इति पदं कुतः गृहीतम् इति यद्विवरणम् अग्रे उच्यमानं वर्तते अधुना, तेन विवरणेन इदमपि स्पष्टं भविष्यति। नाम समर्थः पदविधिः इत्यत्र समर्थपदार्थस्य कः अर्थः? प्रकृते समर्थपदार्थस्य कः अर्थः? अथवा समर्थः पदविधिः इत्यत्र तत्र सामर्थ्यं यदुक्तं, प्रकृते च यत् समर्थपदेन यत् सामर्थ्यम् उच्यमानं वर्तते, तयोः कश्चन यः भेदः वर्तते सः कः भेदः इत्यपि विषयः अत्र स्पष्टः भविष्यति। इत्यत आह किमाह? सामर्थ्यं परिनिष्ठितत्वम् इति मूले उक्तम्। सामर्थ्यं परिनिष्ठितत्वम्, अत्र सामर्थ्यस्य अर्थः ईषद्भिन्नः वर्तते भोः। सामर्थ्यं नाम परिनिष्ठितत्वम् अत्र ग्राह्यम् इत्यर्थः। इदानीं परिनिष्ठितत्वम् अपि नाम किं तदग्रे वक्ष्यते, तस्यापि स्पष्टता भविष्यति। व्याख्याक्रमम् अनुसरामः। कथयति समर्थः पटुः शक्तः इति पर्यायाः इति। समर्थशब्दस्य एते पर्यायशब्दाः भवन्ति के? पटुः अथवा शक्तः। शक्तः नाम समर्थः, समर्थः नाम शक्तः इति पर्यायशब्दाः। तर्हि अत्र पटुत्वार्थः वा शक्तत्वार्थः वा अथवा पट्वर्थः वा शक्तार्थो वा ग्राह्यः तदग्रे कथयन् अस्ति। तज्ज्ञास्यते अग्रिमविवरणेन ज्ञास्यते। शक्तत्वञ्च कार्योत्पादनयोग्यत्वम् इति। शक्तत्वं यद् वर्तते तत् नाम कार्यस्य कार्यं किम्? अत्र तद्धितप्रत्यय
तद्धित् प्रत्ययरूपं कार्यमत्र खलु कर्तव्यं वर्तते, विधानं कर्तव्यं वर्तते किल। अतः शक्तत्वं यद् वर्तते तत् कार्योत्पादनयोग्यत्वं भवति। नाम कस्यचित् कार्यस्य उत्पादनाय योग्यता या भवति तत्कार्योत्पादनयोग्यत्वं शक्तत्वं भवति इत्यर्थः। एवं खलु अग्रे कथयति शब्दस्य च कार्यम् अर्थप्रतिपादनमेव इति। शब्दः यः कश्चन वर्तते तस्य कार्यं किं वर्तते, अर्थस्य प्रतिपादनं तस्य कार्यं भवति न वा। तच्छक्तत्वं च कृतेषु एव सन्धिकार्येषु सम्भवति इति। नाम तत्र उक्तं कार्योत्पादनयोग्यत्वं शक्तत्वं समीचीनम्। शब्दस्य च कार्यं नाम कार्यं किम्, अर्थप्रतिपादनं। नाम अर्थप्रतिपादनत्वं शक्तत्वं प्रकृते स्वीकर्तव्यम्। एवं खलु। तच्च कस्मिन् वर्तते अथवा कस्य वर्तते, शब्दस्य वर्तते। अथवा किन्निष्ठं वर्तते अथवा इति चेत् शब्दनिष्ठं वर्तते, नाम शब्दे वर्तते इत्यर्थः। एवं खलु। तच्छक्तत्वं च कृतेषु एव सन्धिकार्येषु सम्भवति इति। एवं खलु। नाम यत्र सन्धिकार्यं जातं वर्तते तत्रैव तच्छक्तत्वं भवति, अन्यथा न भवति। तथा च कथयति तथा च कृतसन्धिकार्यत्वमेव सामर्थ्यमिह पर्यवस्यति इति। नाम कृतसन्धिकार्यत्वमेव अत्र सामर्थ्यम् इत्युच्यते। तदाह कृतसन्धिकार्यत्वम् इति यावत् इति। नाम कृतसन्धिकार्यत्वम् इति यावत् मूले उक्तं, नाम परिनिष्ठितत्वम् इत्यस्य अर्थः अयं। नाम सन्धिकार्यं विधाय एव निष्पन्नः यः अस्माकं पुरतः शब्दः तस्मादेव प्रत्ययः भविष्यति, नान्यथा। तत्र अस्माभिः उदाहरणं द्रष्टव्यं वर्तते, एकं निदर्शनम् अत्र द्रष्टव्यं वर्तते। यद्यपि अग्रे अग्रे स्पष्टी भविष्यति, तथापि अत्रापि चर्चा तद्विषये कर्तव्या वर्तते। तत्र उदाहरणं प्रसिद्धं स्वीक्रियते, सौत्थितिः। किमुदाहरणं, सौत्थितिः। आदौ सौत्थितिः इत्यस्य रूपसिद्धिः द्रष्टव्या अस्माभिः। तदनन्तरं किमर्थं प्रकृते, यद्यपि अयं विचारः प्रकृते व्याख्यायां नोक्तः, परन्तु व्याख्यान्तराणि अथवा स्थलान्तराणि वीक्ष्य इदमुदाहरणं भवतां सरलतायै अत्र प्रतिपाद्यमानम् अस्ति। अस्तु, तर्हि तत्र सूत्थितस्य अपत्यं पुमान् सौत्थितिः इति भवति। समीचीनं। तत्रापि आदौ सूत्थितशब्दः अस्माभिः साधनीयः वर्तते। तत्र सु उत्थित अनयोः तत्र सवर्णदीर्घसन्धिं कृत्वा तत्र सूत्थित इति शब्दः सिद्धः भवति। शोभनम् उत्थितं यस्य अथवा प्रकारान्तरेण अपि तत्र अर्थसङ्गत्या विग्रहः कर्तुं शक्यते। सः सूत्थितः भवति। नाम सु इति तत्र प्रादिः भवति कश्चन, ततः परम् उद् उपसर्गपूर्वकात् स्थाधातोः क्तप्रत्ययान्तं पदं भवति उत्थित इति, अथवा क्तप्रत्ययान्तशब्दः भवति उत्थित इति। तत्र उभयोः मेलनेन सवर्णदीर्घं कृत्वा सूत्थित इति साध्यते। ततः अग्रे अत्र अग्रिमा प्रक्रिया आरब्धा भवति। अतः अद्य तावत् वयं सामर्थ्यं नाम कृतसन्धिकार्यत्वस्य यद् उदाहरणम् अस्माभिः अद्य आरब्धं वर्तते, नाम सौत्थितिः इति साधनीयं वर्तते,
ततः परं वयं ज्ञास्यामः नाम कृतसन्धिकार्यत्वं कुतः आवश्यकम् अथवा परिनिष्ठितत्वं नाम किम् इति पूर्णतया वयं कृतसन्धिकार्यत्वस्यापि उदाहरणमुखेन यदा व्याख्यां करिष्यामः तदा स्पष्टी भविष्यति। तच्च वयम् अग्रिमे पाठे ज्ञास्यामः। अद्य तावत् एतावानेव विशेषः अत्र उच्यते। अग्रे सन्ति इतोपि विशेषाः आधारभूताः, ते ज्ञाताः भविष्यन्ति। तदनन्तरं वयं तद्धितप्रपञ्चे प्रवेक्ष्यामः। मङ्गलं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितप्रकरणस्य एषः प्रथमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।